ॐ नमो नारायण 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 ॐ नमो नारायणाय नमोऽस्तु ते ॐ नमो नारायण वासुदेव नमो नमः ॐ वासुदेव नमो नमः अस्य श्रीपुरुषोत्तम योग ओम अस्य श्री पुरुषोत्तम योग श्री भगवान वाच ऊर्ध्वम् ऊर्ध्वमूलमदः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यतं वेद स वेदवित् तदश्चोर्ध्वप्रसूता तस्य शाखा गुणप्रबुद्धा विषयप्रबालाम् आदस्य मूलाननुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपंशे तथोपलभ्यते नान्तो न चार्दि न च सम्प्रतिष्ठाम् अस्वस्थमेनं सुविरूढमूलं शङ्खछत्रेन्द्रेण चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृतकामा द्वन्द्वे विमुक्ता सुखदुःखसङ्गे गच्छन्तमूढा पदं व्ययं ततः न तद्भासते सूर्यो न शताङ्को न पावक यद् गत्वा न निवर्तन्ते तद्धाम परमं मम ममेवासो जीवलोके जीवभूतसनातन मनसष्टानीन्द्रियाणि प्रवृत्तानि कर्षति शरीरं यदवाप्नोति यच्चाप्तग्रामधीश्वरः गृहीत्वेतानि संयाति वायुगन्धानि वासयात् श्रोत्रं चक्षुपसनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते उत्क्रामन्तं धितं वापि भूजानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषं यतन्तो योगिनश्चैनं पश्यन्त्यात्मनिवृत्तं यतन्तो व्यकुतात्मानो नैनं पश्यत चेदश यदादित्यगतं तेजो जगद्भासयत्यखिलम् यच्चन्द्रमसि यच्चाग्नौ तत्तेजोविधि मामकं गामा विसर्जभूतानि धारयाम्यहमोजुषा ओष्णामि च औषधिः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनादिहमाथितः प्राणापानसमायुक्तः पच्चामन्यं चतुर्विधं सर्वस्य चाहम् हृदि सन्निविष्टो मत्तः स्मृतिज्ञानं बोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकुद्वेदविदि चाहं द्वाविमपुरुषलोकेऽक्षरश्चाक्षरैव च क्षरः सर्वाणि भूतानि कुटत अक्षर उच्यते उत्तमः पुरुषत्वन्यपरमाद्भुतायतं यो लोकत्रयमाविश्य बिभर्त्य व्यय ईश्वर यस्माक्षरमतीतोऽहमक्षरादपि चोतम् अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमम् स सर्वविद भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रमिदमुक्तमया नद एतत् बुद्ध्वा बुद्धिमान् स्यादकुतकुत्यस्य भारत ॐ नारायण नारायण नारायणाय नमोऽस्तु ते नारायण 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 नमोऽस्तु ते नारायण नारायण नमोऽस्तु ते नारायण नारायण नमो नमः नारायण नारायण नमो नमः नारायण नारायण नमो नमः नारायण नारायण नमो नमः ॐ नारायण नारायण नमोऽस्तु ते।